प्राजापत्यं पवित्रं सदद्यामगमरण्मयं तेन ब्रह्म वैरावयं पूजं ब्रह्मवणीमहि इन्द्रस्य नीति सर्वापणादो सोम सद्यावर्ण समीक्षाः यमराजाः प्रवणाविपणादो जातवेदामूर्धीन्द्यापणादो भोर्भवस्वः तक्षिघोरावणीमहे जातं विज्ञाय जातं विज्ञापतये देवीः ज्योतिरत्नाः सतीमणिन्द्रः ओङ्गञ्जगादवर्णितं सन्नागणपतेः सङ्कदत्पदे ॐ तां देशां देशान्ते अरुणाय नमः सर्वमराधनीश्वर्जितं तद्वारा। ओम भवाय नमः, ओम भवलिंगाय नमः, ओम सर्वाय नमः, ओम सर्वलिंगाय नमः, ओम शिवाय नमः, ओम शिवलिंगाय नमः, ओम ज्वलाय नमः, ज्वललिंगाय नमः, ओम आत्माय नमः, आत्मलिंगाय नमः, परमाय नमः, परमलिंगाय नमः, परम दर्शी कற்பக महागणपतये नमः। ओम यजसामगायन्नास्ते।